शृङ्गारपद्धतिः दशमी। शौरेशृङ्गारचेष्टानां प्रसूतिं पादुकां भजे। यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः। शौरेशृङ्गारचेष्टानां प्रसूतिं पादुकां भजे। यां येष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः। प्रणतत्रिदशेन्द्रमौलिमाला मकरन्दार्द्रपरागपङ्किलेन अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः। अवदात हिमांशुकानुशक्तं पदरक्षे त्वयि रङ्गिणः कदाचित्। किमपि स्थितमद्वितीयमाल्यं विरलावस्थितमौक्तिकं स्मरामि। असहायगृहीतरङ्गनाथा अवरोधाङ्गणसीम्नि पादुके त्वां सुदृशस्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः। निर्विश्यमानमपि नूतनसन्निवेशं कैवल्यकल्पितविभूषणकायकान्तिं कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गारनित्यरसिकं मणिपादरक्षे। निद्रायितस्य कमितुर्मणिपादुके त्वं पर्यङ्किका परिसरं प्रतिपद्यमाना श्वासानिलप्रचलितेन भजस्य भीक्ष्णं नाभीसरोजरजसा नवमङ्गरागं। शयितवति रजन्यां पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरं वर्तसे त्वं। फणिपतिशयनीयादुत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा। चरणकमलसङ्गाद्रङ्गनाथस्य नित्यं निगमपरिमलं त्वं पादुके निर्वमन्ति। नियतमतिशयाना वर्तसे सावरोधं हृदयमधिवसन्तीं मालिकां वैजयन्तीम्। उपनिषदबलाभिर्नित्यमुत्तंसनीयं किमपि जलधिकन्या हस्तसंवाहनार्हं। तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तच्चारुचाणूरहन्तुः। अखिलान्तःपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथः विहारविक्रान्तिसहचरीं भवतीम्। अखिलान्तःपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथः विहारविक्रान्तिसहचरीं भवतीम्। इति श्रीपादुकासहस्रे शृङ्गारपद्धतिः दशमी।